दोस्तों, कभी आपने ऐसा सुना है कि एक मंत्र जो सिर्फ सुनकर किसी की किस्मत पलट गई हो? मैं भी नहीं मानता था जब तक मैंने खुद एक ऐसी कहानी नहीं सुनी जिससे मेरी सोच ही बदल गई। एक छोटा सा मंत्र, न कोई तांत्रिक क्रिया, न कोई बड़ा अनुष्ठान, सिर्फ सुनना है और यकीन मानिए इस मंत्र ने 3 आम लोगों की ज़िंदगी ही बदल दी। कोई था जो कर्ज में डूबा हुआ था, कोई सालों से नौकरी ढूंढ रहा था और कोई एक इंसान ऐसा था जो बस दुआ कर रहा था कि उसके जीवन में चमत्कार हो जाए। और फिर यह मंत्र आया उनकी ज़िंदगी में और कुछ ही महीनों में तीनों करोड़पति बन गए। अब आप सोच रहे होंगे, क्या सच में कोई मंत्र इतना ताकतवर हो सकता है? कहीं ये बस किस्सा तो नहीं है? तो जनाब, यह मानने के लिए इस वीडियो को पूरा देखिए, क्योंकि आगे हम न सिर्फ आपको यह मंत्र सुनाएंगे बल्कि बताएंगे क्यों इस मंत्र में इतना चमत्कारिक है और कैसे ये आपकी किस्मत पर देता है। तो अंत तक बने रहे और सुनिए उस दिव्य चमत्कारिक मंत्र को। मंत्र इस प्रकार हैं। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं
गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा।
ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवर्ष सर्वजनं मे वर्षमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवर्ष सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवर्ष सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवर्ष सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा।
ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरद सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरद सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानः स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरद सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानस्य स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपते वरवरदः सर्वजनं मे वश्यमानयः स्वाहा। ॐ